श्री वटसावित्री स्तोत्र। पद्मपत्रसमासीनं ब्राह्मणं च चतुर्भुजम् उपवीतधरं देवं साक्ष्यसूत्रकमण्डलुं वामोत्सङ्गता तस्य सावित्री ब्राह्मणः प्रिया। आदित्यवर्णां धर्मज्ञां साक्ष्यमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणं कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वे। वीणां दधानं देवर्षि नारदं चिन्तयाम्यहम्। सावित्री ब्रह्म गायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं सची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धरवरानने। यन्मया दुष्कृतं सर्वं कृतं जन्म सतैरपि भस्मीभवतु तत्सर्वमवेधव्यं च देहि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज्जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजितासि द्विजे सर्वे स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवी भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। पद्मपत्रसमासीनं ब्राह्मणं च चतुर्भुजम् उपवीतधरं देवं साक्ष्यसूत्रकमण्डलुं वामोत्सङ्गता तस्य सावित्री ब्राह्मणः प्रिया। आदित्यवर्णां धर्मज्ञां साक्ष्यमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणं कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वे। वीणां दधानं देवर्षि नारदं चिन्तयाम्यहम्। सावित्री ब्रह्म गायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं सची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धरवरानने। यन्मया दुष्कृतं सर्वं कृतं जन्म सतैरपि भस्मीभवतु तत्सर्वमवेधव्यं च देहि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज्जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजितासि द्विजे सर्वे स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवी भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। पद्मपत्रसमासीनं ब्राह्मणं च चतुर्भुजम् उपवीतधरं देवं साक्ष्यसूत्रकमण्डलुं वामोत्सङ्गता तस्य सावित्री ब्राह्मणः प्रिया। आदित्यवर्णां धर्मज्ञां साक्ष्यमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणं कालदण्डधरं देवं महिषारूढमेव च। चिन्तयामि च देवेशं सर्वप्राणिहिताय वे। वीणां दधानं देवर्षि नारदं चिन्तयाम्यहम्। सावित्री ब्रह्म गायत्री सर्वदा प्रियभाषिणी। तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं सची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले। त्वमेव च जगन्मातस्त्वमुद्धरवरानने। यन्मया दुष्कृतं सर्वं कृतं जन्म सतैरपि भस्मीभवतु तत्सर्वं मवेधव्यं च देहि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज्जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये। पूजितासि द्विजे सर्वे स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवी भूतानां वन्दनीया सुशोभने। मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। पद्मपत्रसमासीनं ब्राह्मणं च चतुर्भुजम् उपवीतधरं देवं साक्ष्यसूत्रकमण्डलुं। वामोत्सङ्गता तस्य सावित्री ब्राह्मणः प्रिया। आदित्यवर्णां धर्मज्ञां साक्ष्यमालाकरां तथा। धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणं। कालदण्डधरं देवं महिषारूढमेव च। चिन्तयामि च देवेशं सर्वप्राणिहिताय वे। वीणां दधानं देवर्षि नारदं चिन्तयाम्यहम्। सावित्री ब्रह्म गायत्री सर्वदा प्रियभाषिणी। तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं सची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले। त्वमेव च जगन्मातस्त्वमुद्धरवरानने। यन्मया दुष्कृतं सर्वं कृतं जन्म सतैरपि भस्मीभवतु तत्सर्वं मवेधव्यं च देहि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज्जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये। पूजितासि द्विजे सर्वे स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवी भूतानां वन्दनीया सुशोभने। मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। पद्मपत्रसमासीनं ब्राह्मणं च चतुर्भुजम् उपवीतधरं देवं साक्ष्यसूत्रकमण्डलुं। वामोत्सङ्गता तस्य सावित्री ब्राह्मणः प्रिया। आदित्यवर्णां धर्मज्ञां साक्ष्यमालाकरां तथा। धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणं। कालदण्डधरं देवं महिषारूढमेव च। चिन्तयामि च देवेशं सर्वप्राणिहिताय वे। वीणां दधानं देवर्षि नारदं चिन्तयाम्यहम्। सावित्री ब्रह्म गायत्री सर्वदा प्रियभाषिणी। तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं सची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले। त्वमेव च जगन्मातस्त्वमुद्धरवरानने। यन्मया दुष्कृतं सर्वं कृतं जन्म सतैरपि भस्मीभवतु तत्सर्वं। मवेधव्यं च देहि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज्जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजितासि द्विजे सर्वे स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवि भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। पद्मपत्रसमासीनं ब्राह्मणं च चतुर्भुजम् उपवीतधरं देवं साक्ष्यसूत्रकमण्डलुं वामोत्सङ्गता तस्य सावित्री ब्राह्मणः प्रिया। आदित्यवर्णां धर्मज्ञां साक्ष्यमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणं कालदण्डधरं देवं महिषारूढमेव च। चिन्तयामि च देवेशं सर्वप्राणिहिताय वे वीणां दधानं देवर्षि नारदं चिन्तयाम्यहम्। सावित्री ब्रह्म गायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं सची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धरवरानने। यन्मया दुष्कृतं सर्वं कृतं जन्म सतैरपि भस्मीभवतु तत्सर्वं मवेधव्यं च देहि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज्जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजितासि द्विजे सर्वे स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवि भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। पद्मपत्रसमासीनं ब्राह्मणं च चतुर्भुजम् उपवीतधरं देवं साक्ष्यसूत्रकमण्डलुं वामोत्सङ्गता तस्य सावित्री ब्राह्मणः प्रिया। आदित्यवर्णां धर्मज्ञां साक्ष्यमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणं कालदण्डधरं देवं महिषारूढमेव च। चिन्तयामि च देवेशं सर्वप्राणिहिताय वे वीणां दधानं देवर्षि नारदं चिन्तयाम्यहम्। सावित्री ब्रह्म गायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं सची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धरवरानने। यन्मया दुष्कृतं सर्वं कृतं जन्म सतैरपि भस्मीभवतु तत्सर्वं मवेधव्यं च देहि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज्जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजितासि द्विजे सर्वे स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवि भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। पद्मपत्रसमासीनं। ब्राह्मणं च चतुर्भुजम् उपवीतधरं देवं साक्ष्यसूत्रकमण्डलुं वामोत्सङ्गता तस्य सावित्री ब्राह्मणः प्रिया। आदित्यवर्णां धर्मज्ञां साक्ष्यमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणं कालदण्डधरं देवं महिषारूढमेव च। चिन्तयामि च देवेशं सर्वप्राणिहिताय वे वीणां दधानं देवर्षि नारदं चिन्तयाम्यहम्। सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं सची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धरवरानने। यन्मया दुष्कृतं सर्वं कृतं जन्म सतैरपि भस्मीभवतु तत्सर्वं मवेधव्यं च देहि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज्जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजितासि द्विजे सर्वे स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवी भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। पद्मपत्रसमासीनं ब्राह्मणं च चतुर्भुजम् उपवीतधरं देवं साक्ष्यसूत्रकमण्डलुं वामोत्सङ्गता तस्य सावित्री ब्राह्मणः प्रिया। आदित्यवर्णां धर्मज्ञां साक्ष्यमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणं कालदण्डधरं देवं महिषारूढमेव च। चिन्तयामि च देवेशं सर्वप्राणिहिताय वे वीणां दधानं देवर्षि नारदं चिन्तयाम्यहम्। सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं सची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धरवरानने। यन्मया दुष्कृतं सर्वं कृतं जन्म सतैरपि भस्मीभवतु तत्सर्वं मवेधव्यं च देहि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज्जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजितासि द्विजे सर्वे स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवी भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। पद्मपत्रसमासीनं ब्राह्मणं च चतुर्भुजम् उपवीतधरं देवं साक्ष्यसूत्रकमण्डलुं वामोत्सङ्गता तस्य सावित्री ब्राह्मणः प्रिया। आदित्यवर्णां धर्मज्ञां साक्ष्यमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणं कालदण्डधरं देवं महिषारूढमेव च। चिन्तयामि च देवेशं सर्वप्राणिहिताय वे वीणां दधानं देवर्षि। नारदं चिन्तयाम्यहम्। सावित्री ब्रह्म गायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं सची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धरवरानने। यन्मया दुष्कृतं सर्वं कृतं जन्म सतैरपि भस्मीभवतु तत्सर्वं मवेधव्यं च देहि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज्जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजितासि द्विजे सर्वे स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवि भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। पद्मपत्रसमासीनं ब्राह्मणं च चतुर्भुजम् उपवीतधरं देवं साक्ष्यसूत्रकमण्डलुं वामोत्सङ्गता तस्य सावित्री ब्राह्मणः प्रिया। आदित्यवर्णां धर्मज्ञां साक्ष्यमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणं कालदण्डधरं देवं महिषारूढमेव च। चिन्तयामि च देवेशं सर्वप्राणिहिताय वे वीणां दधानं देवर्षि नारदं चिन्तयाम्यहम्। सावित्री ब्रह्म गायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं सची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धरवरानने। यन्मया दुष्कृतं सर्वं कृतं जन्म सतैरपि भस्मीभवतु तत्सर्वं मवेधव्यं च देहि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज्जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजितासि द्विजे सर्वे स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवि भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। पद्मपत्रसमासीनं ब्राह्मणं च चतुर्भुजम् उपवीतधरं देवं साक्ष्यसूत्रकमण्डलुं वामोत्सङ्गता तस्य सावित्री ब्राह्मणः प्रिया। आदित्यवर्णां धर्मज्ञां साक्ष्यमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणं कालदण्डधरं देवं महिषारूढमेव च। चिन्तयामि च देवेशं सर्वप्राणिहिताय वे वीणां दधानं देवर्षि नारदं चिन्तयाम्यहम्। सावित्री ब्रह्म गायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं सची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धरवरानने। यन्मया दुष्कृतं सर्वं कृतं जन्म सतैरपि भस्मीभवतु तत्सर्वं मवेधव्यं च देहि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज्जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजितासि द्विजे सर्वे स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवी भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। पद्मपत्रसमासीनं ब्राह्मणं च चतुर्भुजम् उपवीतधरं देवं साक्ष्यसूत्रकमण्डलुं वामोत्सङ्गता तस्य सावित्री ब्राह्मणः प्रिया। आदित्यवर्णां धर्मज्ञां साक्ष्यमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणं कालदण्डधरं देवं महिषारूढमेव च। चिन्तयामि च देवेशं सर्वप्राणिहिताय वे वीणां दधानं देवर्षि नारदं चिन्तयाम्यहम्। सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं सची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धरवरानने। यन्मया दुष्कृतं सर्वं कृतं जन्म सतैरपि भस्मीभवतु तत्सर्वं मवेधव्यं च देहि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज्जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजितासि द्विजे सर्वे स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवी भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। पद्मपत्रसमासीनं ब्राह्मणं च चतुर्भुजम् उपवीतधरं देवं साक्ष्यसूत्रकमण्डलुं वामोत्सङ्गता तस्य सावित्री ब्राह्मणः प्रिया। आदित्यवर्णां धर्मज्ञां साक्ष्यमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणं कालदण्डधरं देवं महिषारूढमेव च। चिन्तयामि च देवेशं सर्वप्राणिहिताय वे वीणां दधानं देवर्षि नारदं चिन्तयाम्यहम्। सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं सची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धरवरानने। यन्मया दुष्कृतं सर्वं कृतं जन्म सतैरपि भस्मीभवतु तत्सर्वं मवेधव्यं च देहि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज्जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजितासि द्विजे सर्वे स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवी भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। पद्मपत्रसमासीनं ब्राह्मणं च चतुर्भुजम् उपवीतधरं देवं साक्ष्यसूत्रकमण्डलुं वामोत्सङ्गता तस्य सावित्री ब्राह्मणः प्रिया। आदित्यवर्णां धर्मज्ञां साक्ष्यमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणं कालदण्डधरं देवं महिषारूढमेव च। चिन्तयामि च देवेशं सर्वप्राणिहिताय वे। वीणां दधानं देवर्षि नारदं चिन्तयाम्यहम्। सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं सची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धरवरानने। यन्मया दुष्कृतं सर्वं कृतं जन्म सतैरपि भस्मीभवतु तत्सर्वं मवेधव्यं च देहि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज्जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजितासि द्विजे सर्वे स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवि भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते। पद्मपत्रसमासीनं ब्राह्मणं च चतुर्भुजम् उपवीतधरं देवं साक्ष्यसूत्रकमण्डलुं वामोत्सङ्गता तस्य सावित्री ब्राह्मणः प्रिया। आदित्यवर्णां धर्मज्ञां साक्ष्यमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणं कालदण्डधरं देवं महिषारूढमेव च। चिन्तयामि च देवेशं सर्वप्राणिहिताय वे। वीणां दधानं देवर्षि नारदं चिन्तयाम्यहम्। सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं सची लक्ष्मीस्त्वं प्रभा चन्द्रमण्डले त्वमेव च जगन्मातस्त्वमुद्धरवरानने। यन्मया दुष्कृतं सर्वं कृतं जन्म सतैरपि भस्मीभवतु तत्सर्वं मवेधव्यं च देहि मे। अवियोगो यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज्जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजितासि द्विजे सर्वे स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवि भूतानां वन्दनीया सुशोभने मया दत्ता च पूजेयं त्वं गृहाण नमोऽस्तु ते।